शालिवाहन शकवर्षः 39+19 शततमवर्षः 19+150 शततमवर्षः क्रोधि संवत्सरः दक्षिणायनः वर्ष ऋतुः श्रावणमासः हुण्डिमि तिथिः शुक्लपक्षः धनिष्ठ नक्षत्रः शोभनयोगः। हरि ओम्। सर्वेभ्यः नमस्कारः। हरि ओम्। सुप्रभातं। शुभदिनः। अद्य संस्कृतदिनं जानाति वा? आं जानामि। अद्य पञ्चवादने उत्तिष्ठामि स्म। अहमपि संस्कृतपर्वणदिनः, अतः शीघ्रम् उत्तिष्ठामि स्म। संस्कृतभाषा अस्माकं भारतदेशस्य प्राचीनभाषा अस्ति। संस्कृतभाषा देवभाषा अस्ति इति मन्यते। जनाः षड्वादने उत्तिष्ठति। तेन दिनचर्या कथम् अस्ति इति पश्यामः वा? अस्तु, पश्यामः। कौसल्या सुप्रजा रामपूर्वा सन्ध्या प्रवर्तते। उत्तिष्ठ नैषार्दूला कर्तव्यं दैववार्विकम्। उत्तिष्ठोत्तिष्ठ गोविन्द उत्तिष्ठ गरुडध्वज उत्तिष्ठ कमलाकान्ता त्रैलोक्यं मङ्गलं कुरु। मातस्तमस्त जगतां मधुकैटभारे रक्षो विहारिणि मनोहर दिव्यमूर्ते श्री स्वामिनि शतजनप्रिय दानशीले श्री वेङ्कटेश ललिते तव सुप्रभातमरविन्दलोचने भवतु प्रसन्नमुखचन्द्रमण्डले विधिशङ्करेन्द्रवनिता विवर्चिते दशशैलनाथ ललिते दयानिधे अर्त्यादि सप्तऋषया विभुवस्तु सन्ध्याम् आकाश सिन्धु कमल। प्रत्येकवादसदने विदेशमन्त्रिणः एस् जयशङ्करस्य बृहत् वक्तव्यम्। वाल्मीकिरामायण प्रशिक्षणवर्गस्य आयोजनं सञ्जातम्। क्रीडावार्ताः। महालिङ्गेश्वर विद्यानिकेतने छात्राः कबड्डी खो-खो पन्द्यावली च प्रथमस्थानं गच्छन्ति।
भवति। इदानीं संस्कृत अक्षरमाला शास्त्रीयरूपेण कथं शक्तः भवति इति शृण्वामः। अ आ इ ई उ ऊ ऋ ए ऐ ओ औ ङ ख ख ग घ ङ छ छ ज